सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छद्रः स एव सः। सत्त्वानुरूपा सर्वस्य सत्त्वानुरूपा सर्वस्य सत्त्वानुरूपा सर्वस्य सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धा भवति भारत। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो श्रद्धामयोऽयं पुरुषो यो यच्छद्रः स एव सः। यो यच्छद्रः स एव सः। श्रद्धामयोऽयं पुरुषो यो यच्छद्रः स एव सः। श्रद्धामयोऽयं पुरुषो यो यच्छद्रस्व एव स सः। एव सः। तो अवग्रह आला की जरा लांबवायचा आहे हां. मग यो थोडासा लांबवायचा आहे तो. सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत. श्रद्धामयोऽयं पुरुषो यो यच्छद्रः स एव सः. सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत. श्रद्धामयोऽयं पुरुषो यो यच्छद्रः स एव सः. सः एव सः.